श्रीगणेशाय नमः। अथ श्री शनिस्तोत्रम्। ॐ शनैश्चरः स्वधाकारे छायाभूसूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनाद्युते द्वादशस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः गोचरे जन्मलग्ने च वाप्स्वन्तर्दशासु च। ॐ अस्य श्री राहुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः राहुर्देवता राहुप्रसाद सिद्ध्यर्थे पाठे विनियोगः। कश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहु सूर्यरिपुश्चैव विषज्वाले भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बले भुजगेशस्तीक्ष्णदष्टः क्रूरकर्मा ग्रहाधिपः द्वादशैस्तानि नामानि नित्यं यो नियतः पठेत् जपत्वा तु प्रतिमां रम्यां शीशजां मासु सुस्थितां नीलैर्गन्धाक्षतः पुष्पैः भक्त्या सम्पूज्य यत्नतः विधिना वह्निमादाय दुर्वान्नाज्याहुतिः क्रमात् तन्मन्त्रेणैव जुहुयात् ध्यावदष्टोत्तरं शतम् उत वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकं सर्वापद्वी निवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः। राहु करालवदन रविचन्द्र भयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा। सिंहिकासुत सूर्यारे सिद्धगन्धर्वपूजित सिंहवाह नमस्तुभ्यं सर्वान् रोगान् निवारय। कृपाणफलकाहस्त त्रिशूलिन् वरदायक गरलातिगरलास्य गदान्मे नाशयाखिलान् स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहु दुष्टस्थान् गतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत् विषान्न जायते भीतिः महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात्। एवं पठेदनुदिनं स्तवराजमेतं मत्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगः सुरप्ति प्रसन्नः। सं सिद्धनाथं प्रणमति चरणं वायुपुत्रं च रौद्रं वं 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 विश्वरूपं ह ह ह ह हसितं गर्जितं मेघछत्रं तं त्रैलोक्यनाथं तपति दिनकरं तं त्रिनेत्रस्वरूपं कं कन्दर्पवश्यं कमलमनहरं शाकिनीकालरूपं रं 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 रामदूतं रणगजदमितं रावणच्छेददक्षं बं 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 बालरूपं नतगिरिचरणं कम्पितं सूर्यबिम्बं मं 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 मन्त्रसिद्धिं कपिकुलतिलकं मर्दनं साकिनीनां हुं हुं हुङ्कारबीजं हनति हनुमन्तं हन्यते शत्रुसैन्यं दं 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 दीर्घरूपं धरकरशिखरं पातितं मेघनादम् ॐ ॐ उच्चाटितं वै सकलभूतलं योगिनीवृन्दरूपं छं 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 क्षिप्रवेगं क्रमति च जलधिं ज्वालितं रक्षदुर्गं क्षेम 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 तत्वं
धनुरुहकुलं मुच्यते बिम्बकारं कं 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 कालदुष्टं जलनिधितरणं राक्षसानां विनाशे दक्षं श्रेष्ठं कवीनां त्रिभुवनचरतां प्राणिनां प्राणरूपं राम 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 ह्रासतत्त्वं त्रिभुवनचरितं दैवतं सर्वभूते देवानां च त्रयाणां फणिभुवनधरं व्यापकं वायुरूपं त्वं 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 वेदतत्त्वं बहुऋचयजुषं श्यामचाथर्वरूपं कं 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 कन्दने त्वं ननु कमलतले राक्षसान् रौद्ररूपान् खं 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 खड्गहस्तं झटिति भुवितले तोटितं नागपाशम् ॐ ॐ ओङ्काररूपं त्रिभुवनपठितं वेदमन्त्राधिमन्त्रम् सङ्ग्रामे शत्रुमध्ये जलनिधितरणे व्याघ्रसिंहे च सर्पे राजद्वारे च मार्गे गिरिगुहविवरे चोषरे कन्दरे वा भूतप्रेतादियुक्ते ग्रहगणविषये शाकिनी डाकिनीनां देशे विस्फोटकानां ज्वरवमनशिरः पीडने नाशकस्त्वम् ॐ शनैश्चरः स्वधाकारे छायाभूसूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनाद्युते द्वादशस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः गोचरे जन्मलग्ने च वाप्स्वन्तर्दशासु च ॐ अस्य श्री राहुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः राहुर्देवता राहुप्रसादसिद्ध्यर्थे पाठे विनियोगः कश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः राहु सूर्यरिपुश्चैव विषज्वाले भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बले भुजगेशस्तीक्ष्णदष्टः क्रूरकर्मा ग्रहाधिपः द्वादशैस्तानि नामानि नित्यं यो नियतः पठेत् जपत्वा तु प्रतिमां रम्यां शीशजां मासु सुस्थितां नीलैर्गन्धाक्षतः पुष्पैः भक्त्या सम्पूज्य यत्नतः विधिना वह्निमादाय दुर्वान्नाज्याहुतिः क्रमात् तन्मन्त्रेणैव जुहुयात् यावदष्टोत्तरं शतम् उत वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकं सर्वापद्वी निवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः राहु करालवदन रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुतसूर्यारे सिद्धगन्धर्वपूजित सिंहवाह नमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्त त्रिशूलिन् वरदायक गरलातिगरलास्य गदान्मे नाशयाखिलान् स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहु दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत् विषान्न जायते भीतिः महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठेदनुदिनं स्तवराजमेतं मत्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगः सुरप्ति प्रसन्नः सं सिद्धनाथं
प्रणमति चरणं वायुपुत्रं च रौद्रं वं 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 विश्वरूपं ह ह ह ह हसितं गर्जितं मेघछत्रम् तं तं त्रैलोक्यनाथं तपति दिनकरं तं त्रिनेत्रस्वरूपं कं कं कन्दर्पवश्यं कमलमनहरं शाकिनीकालरूपं रं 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 रामदूतं रणगजदमितं रावणच्छेददक्षं बं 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 बालरूपं नतगिरिचरणं कम्पितं सूर्यबिम्बं मं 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 मन्त्रसिद्धिं कपिकुलतिलकं मर्दनं साकिनीनां हुं हुं हुंकारबीजं हनति हनुमन्तं हन्यते शत्रुसैन्यं दं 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 दीर्घरूपं धरकरशिखरं पातितं मेघनादम् ॐ ॐ उच्चाटितं वै सकलभूतलं योगिनीवृन्दरूपं छं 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 क्षिप्रवेगं क्रमति च जलधिं ज्वालितं रक्षदुर्गं क्षें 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 क्षेमतत्त्वं धनुरुहकुलं मुच्यते बिम्बकारं कं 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 कालदुष्टं जलनिधितरणं राक्षसानां विनाशे दक्षं श्रेष्ठं कवीनां त्रिभुवनचरतां प्राणिनां प्राणरूपं रां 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 ह्रासतत्त्वं त्रिभुवनचरितं दैवतं सर्वभूते देवानां च त्रयाणां फणिभुवनधरं व्यापकं वायुरूपं त्वं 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 वेदतत्त्वं बहुऋचयजुषं शामचाथर्वरूपं कं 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 कन्दने त्वं ननु कमलतले राक्षसान् रौद्ररूपान् खं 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 खड्गहस्तं झटिति भुवितले तोटितं नागपाशं ॐ ॐ ओङ्काररूपं त्रिभुवनपठितं वेदमन्त्राधिमन्त्रं सङ्ग्रामे शत्रुमध्ये जलनिधितरणे व्याघ्रसिंहे च सर्पे राजद्वारे च मार्गे गिरिगुहविवरे चोषरे कन्दरे वा भूतप्रेतादियुक्ते ग्रहगणविषये शाकिनी डाकिनीनां देशे विस्फोटकानां ज्वरवमनशिरः पीडने नाशकस्त्वम् ॐ शनैश्चरः स्वधाकारे छायाभूसूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनाद्युते द्वादशस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः गोचरे जन्मलग्ने च वाप्स्वन्तर्दशासु च ॐ अस्य श्री राहुस्तोत्रमहामन्त्रस्य वामदेवऋषिः अनुष्टुप् छन्दः राहुर्देवता राहुप्रसादसिद्ध्यर्थे पाठे विनियोगः कश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः राहु सूर्यरिपुश्चैव विषज्वाले भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बले भुजगेशस्तीक्ष्णदष्टः क्रूरकर्मा ग्रहाधिपः द्वादशैस्तानि नामानि नित्यं यो नियतः पठेत् जपत्वा तु प्रतिमां रम्यां शीशजां मासु सुस्थितां नीलैर्गन्धाक्षतः पुष्पैः भक्त्या सम्पूज्य यत्नतः विधिना वह्निमादाय दुर्वान्नाज्याहुतिः क्रमात् तन्मन्त्रेणैव जुहुयात् यावदष्टोत्तरं शतम् उत वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकं सर्वापद्वी निवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः राहु करालवदन रविचन्द्र भयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुत सूर्यारे
सिद्धगन्धर्वपूजित सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय। कृपाणफलकाहस्त त्रिशूलिन् वरदायक गरलातिगरलाश्य गदान्मे नाशयाखिलान्। स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे। इति सम्प्रार्थितो राहु दुष्टस्थान् गतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत्। विषान्न जायते भीतिः महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात्। एवं पठेदनुदिनं स्तवराजमेतं मत्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगः सुरप्ति प्रसन्नः। सं सिद्धनाथं प्रणमति चरणं वायुपुत्रं च रौद्रं वं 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 विश्वरूपं ह ह ह ह हसितं गर्जितं मेघछत्रम्। तं त्रैलोक्यनाथं तपति दिनकरं तं त्रिनेत्रस्वरूपं कं कन्दर्पवश्यं कमलमनहरं शाकिनीकालरूपं। रं रामदूतं रणगजदमितं रावणच्छेददक्षं बं बं बालरूपं नतगिरिचरणं कम्पितं सूर्यबिम्बं। मं मन्त्रसिद्धिं कपिकुलतिलकं मर्दनं साकिनीनां हुं हुंकारबीजं हनति हनुमन्तं हन्यते शत्रुसैन्यं। दं दीर्घरूपं धरकरशिखरं पातितं मेघनादं ॐ उच्चाटितं वै सकलभूतलं योगिनी वृन्दरूपं। छं क्षिप्रवेगं क्रमति च जलधिं ज्वालितं रक्षदुर्गं। क्षेमतत्त्वं धनुरुहकुलं मुच्यते बिम्बकारं। कं कालदुष्टं जलनिधितरणं राक्षसानां विनाशे दक्षं श्रेष्ठं कवीनां त्रिभुवनचरतां प्राणिनां प्राणरूपं। राम ह्रासतत्त्वं त्रिभुवनचरितं दैवतं सर्वभूते देवानां च त्रयाणां फणिभुवनधरं व्यापकं वायुरूपं। त्वं वेदतत्त्वं बहुरिचयजुषं शामचाथर्वरूपं। कं कन्दने त्वं ननु कमलतले राक्षसान् रौद्ररूपान्। खं खड्गहस्तं झटिति भुवितले तोटितं नागपाशं। ॐ ओङ्काररूपं त्रिभुवनपठितं वेदमन्त्राधिमन्त्रम्। सङ्ग्रामे शत्रुमध्ये जलनिधितरणे व्याघ्रसिंहे च सर्पे राजद्वारे च मार्गे गिरिगुहविवरे चोषरे कन्दरे वा भूतप्रेतादियुक्ते ग्रहगणविषये शाकिनी डाकिनीनां देशे विस्फोटकानां ज्वरवमनशिरः पीडने नाशकस्त्वम्। ॐ शनैश्चरः स्वधाकारे छायाभूसूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनाद्युते। द्वादशस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वाप्स्वन्तर्दशासु च। ॐ अस्य श्री राहुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः राहुर्देवता राहुप्रसादसिद्ध्यर्थे पाठे विनियोगः। कश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम्। आदरेण प्रवक्ष्यामि
श्रूयतामवधानतः। राहु सूर्यरिपुश्चैव विषज्वाले भयाननः। सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बले। भुजगेशस्तीक्ष्णदष्टः क्रूरकर्मा ग्रहाधिपः। द्वादशैस्तानि नामानि नित्यं यो नियतः पठेत्। जपत्वा तु प्रतिमां रम्यां शीशजां मासु सुस्थितां। नीलैर्गन्धाक्षतः पुष्पैः भक्त्या सम्पूज्य यत्नतः। विधिना वह्निमादाय दुर्वान्नाज्याहुतिः क्रमात्। तन्मन्त्रेणैव जुहुयात् यावदष्टोत्तरं शतम्। उत वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकम्। सर्वापद्वी निवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः। राहु करालवदन रविचन्द्र भयङ्कर। तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा। सिंहिकासुत सूर्यारे सिद्धगन्धर्वपूजित। सिंहवाह नमस्तुभ्यं सर्वान् रोगान् निवारय। कृपाणफलकाहस्त त्रिशूलिन् वरदायक। गरलातिगरलास्य गदान्मे नाशयाखिलान्। स्वरभानो सर्पवदन सुधाकर विमर्दन। सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे। इति सम्प्रार्थितो राहु दुष्टस्थान् गतोऽपि वा। सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत्। विषान्न जायते भीतिः महारोगस्य का कथा। सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात्। एवं पठेदनुदिनं स्तवराजमेतं। मत्यः प्रसन्नहृदयो विजितेन्द्रियो यः। आरोग्यमायुरतुलं लभते सुपुत्रान्। सर्वे ग्रहा विषमगः सुरप्ति प्रसन्नः। सं सिद्धनाथं प्रणमति चरणं वायुपुत्रं च रौद्रं। वं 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 विश्वरूपं ह ह ह ह हसितं गर्जितं मेघछत्रम्। तं त्रैलोक्यनाथं तपति दिनकरं। तं त्रिनेत्रस्वरूपं कं कन्दर्पवश्यं कमलमनहरं शाकिनी कालरूपं। रं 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 रामदूतं रणगजदमितं रावणच्छेददक्षं। बं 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 बालरूपं नतगिरिचरणं कम्पितं सूर्यबिम्बं। मं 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 मन्त्रसिद्धिं कपिकुलतिलकं मर्दनं साकिनीनां। हुं हुं हुङ्कारबीजं हनति हनुमन्तं हन्यते शत्रुसैन्यं। दं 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 दीर्घरूपं धरकरशिखरं पातितं मेघनादम्। ॐ ॐ उच्चाटितं वै सकलभूतलं योगिनीवृन्दरूपं। छं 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 क्षिप्रवेगं क्रमति च जलधिं ज्वालितं रक्षदुर्गम्। क्षेम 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 क्षेमतत्त्वं धनुरुहकुलं मुच्यते बिम्बकारं। कं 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 कालदुष्टं जलनिधितरणं राक्षसानां विनाशे। दक्षं श्रेष्ठं कवीनां त्रिभुवनचरतां प्राणिनां प्राणरूपं। राम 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 ह्रासतत्त्वं त्रिभुवनचरितं दैवतं सर्वभूते। देवानां च त्रयाणां फणिभुवनधरं व्यापकं वायुरूपं। त्वं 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 वेदतत्त्वं बहुऋचियजुषं श्यामचाथर्वरूपं। कं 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 कन्दने त्वं ननु कमलतले राक्षसान् रौद्ररूपान्। खं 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 खड्गहस्तं झटिति भुवितले तोटितं नागपाशम्। ॐ ॐ ओङ्काररूपं त्रिभुवनपठितं वेदमन्त्राधिमन्त्रम्। सङ्ग्रामे शत्रुमध्ये जलनिधितरणे व्याघ्रसिंहे च सर्पे। राजद्वारे च मार्गे गिरिगुहविवरे चोषरे कन्दरे वा। भूतप्रेतादियुक्ते ग्रहगणविषये शाकिनी डाकिनीनां। देशे विस्फोटकानां ज्वरवमनशिरः पीडने नाशकस्त्वम्। ॐ शनैश्चरः स्वधाकारे
छायाभूसूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनाद्युते द्वादशस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः गोचरे जन्मलग्ने च वाप्स्वन्तर्दशासु च ॐ अस्य श्री राहुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः राहुर्देवता राहुप्रसादसिद्ध्यर्थे पाठे विनियोगः कश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः राहु सूर्यरिपुश्चैव विषज्वाले भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बले भुजगेशस्तीक्ष्णदष्टः क्रूरकर्मा ग्रहाधिपः द्वादशैस्तानि नामानि नित्यं यो नियतः पठेत् जपत्वा तु प्रतिमां रम्यां शीशजां मासु सुस्थितां नीलैर्गन्धाक्षतः पुष्पैः भक्त्या सम्पूज्य यत्नतः विधिना वह्निमादाय दुर्वान्नाज्याहुतिः क्रमात् तन्मन्त्रेणैव जुहुयात् यावदष्टोत्तरं शतम् उत वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकं सर्वापद्वी निवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः राहु करालवदन रविचन्द्र भयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुत सूर्यारे सिद्धगन्धर्वपूजित सिंहवाह नमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्त त्रिशूलिन् वरदायक गरलातिगरलास्य गदान्मे नाशयाखिलान् स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहु दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत् विषान्न जायते भीतिः महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठेदनुदिनं स्तवराजमेतं मत्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगः सुरप्ति प्रसन्नः सं सिद्धनाथं प्रणमति चरणं वायुपुत्रं च रौद्रं वं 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 विश्वरूपं ह ह ह ह हसितं गर्जितं मेघछत्रं तं त्रैलोक्यनाथं तपति दिनकरं तं त्रिनेत्रस्वरूपं कं कन्दर्पवश्यं कमलमनहरं शाकिनीकालरूपं रं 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 रामदूतं रणगजदमितं रावणच्छेददक्षं बं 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 बालरूपं नतगिरिचरणं कम्पितं सूर्यबिम्बं मं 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 मन्त्रसिद्धिं कपिकुलतिलकं मर्दनं साकिनीनां हुं हुं हुङ्कारबीजं हनति हनुमन्तं हन्यते शत्रुसैन्यं दं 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 दीर्घरूपं धरकरशिखरं पातितं मेघनादम् ॐ ॐ उच्चाटितं वै सकलभूतलं योगिनीवृन्दरूपं छं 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 क्षिप्रवेगं क्रमति च जलधिं ज्वालितं रक्षदुर्गं क्षें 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 क्षेमतत्त्वं धनुरुहकुलं मुच्यते बिम्बकारं कं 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 कालदुष्टं जलनिधितरणं राक्षसानां विनाशे
दक्षं श्रेष्ठं कवीनां त्रिभुवनचरतां प्राणिनां प्राणरूपं राम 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 ह्रासतत्त्वं त्रिभुवनचरितं दैवतं सर्वभूते देवानां च त्रयाणां फणिभुवनधरं व्यापकं वायुरूपं त्वं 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 वेदतत्त्वं बहुऋचयजुषं श्यामचाथर्वरूपं कं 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 कन्दने त्वं ननु कमलतले राक्षसान् रौद्ररूपान् खं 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 खड्गहस्तं झटिति भुवितले तोटितं नागपाशम् ॐ ॐ ओङ्काररूपं त्रिभुवनपठितं वेदमन्त्राधिमन्त्रम् सङ्ग्रामे शत्रुमध्ये जलनिधितरणे व्याघ्रसिंहे च सर्पे राजद्वारे च मार्गे गिरिगुहविवरे चोषरे कन्दरे वा भूतप्रेतादियुक्ते ग्रहगणविषये शाकिनी डाकिनीनां देशे विस्फोटकानां ज्वरवमनशिरः पीडने नाशकस्त्वम् ॐ शनैश्चरः स्वधाकारे छायाभूसूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनाद्युते द्वादशस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः गोचरे जन्मलग्ने च वाप्स्वन्तर्दशासु च ॐ अस्य श्री राहुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः राहुर्देवता राहुप्रसादसिद्ध्यर्थे पाठे विनियोगः कश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः राहु सूर्यरिपुश्चैव विषज्वाले भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बले भुजगेशस्तीक्ष्णदष्टः क्रूरकर्मा ग्रहाधिपः द्वादशैस्तानि नामानि नित्यं यो नियतः पठेत् जपत्वा तु प्रतिमां रम्यां शीशजां मासु सुस्थितां नीलैर्गन्धाक्षतः पुष्पैः भक्त्या सम्पूज्य यत्नतः विधिना वह्निमादाय दुर्वान्नाज्याहुतिः क्रमात् तन्मन्त्रेणैव जुहुयात् यावदष्टोत्तरं शतम् उत वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकं सर्वापद्वी निवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः राहु करालवदन रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुतसूर्यारे सिद्धगन्धर्वपूजित सिंहवाह नमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्त त्रिशूलिन् वरदायक गरलातिगरलास्य गदान्मे नाशयाखिलान् स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहु दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत् विषान्न जायते भीतिः महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठेदनुदिनं स्तवराजमेतं मत्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगः सुरप्ति प्रसन्नः सं सिद्धनाथं प्रणमति चरणं वायुपुत्रं च रौद्रं वं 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 विश्वरूपं ह ह ह ह हसितं गर्जितं मेघछत्रम्
तं तं त्रैलोक्यनाथं तपति दिनकरं तं त्रिनेत्रस्वरूपं कं कन्दर्पवश्यं कमलमनहरं शाकिनीकालरूपं रं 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 रामदूतं रणगजदमितं रावणच्छेददक्षं बं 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 बालरूपं नतगिरिचरणं कम्पितं सूर्यबिम्बं मं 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 मन्त्रसिद्धिं कपिकुलतिलकं मर्दनं साकिनीनां हुं हुं हुङ्कारबीजं हनति हनुमन्तं हन्यते शत्रुसैन्यं दं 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 दीर्घरूपं धरकरशिखरं पातितं मेघनादं ॐ ॐ उच्चाटितं वै सकलभूतलं योगिनीवृन्दरूपं छं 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 क्षिप्रवेगं क्रमति च जलधिं ज्वालितं रक्षदुर्गं क्षें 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 क्षेमतत्त्वं धनुरुहकुलं मुच्यते बिम्बकारं कं कालदुष्टं जलनिधितरणं राक्षसानां विनाशे दक्षं श्रेष्ठं कवीनां त्रिभुवनचरतां प्राणिनां प्राणरूपं राम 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 ह्रासतत्त्वं त्रिभुवनचरितं दैवतं सर्वभूते देवानां च त्रयाणां फणिभुवनधरं व्यापकं वायुरूपं त्वं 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 वेदतत्त्वं बहुऋचयजुषं शामचाथर्वरूपं कं कन्दने त्वं ननु कमलतले राक्षसान् रौद्ररूपान् खं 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 खड्गहस्तं झटिति भुवितले तोटितं नागपाशं ॐ ॐ ओङ्काररूपं त्रिभुवनपठितं वेदमन्त्राधिमन्त्रं सङ्ग्रामे शत्रुमध्ये जलनिधितरणे व्याघ्रसिंहे च सर्पे राजद्वारे च मार्गे गिरिगुहविवरे चोषरे कन्दरे वा भूतप्रेतादियुक्ते ग्रहगणविषये शाकिनी डाकिनीनां देशे विस्फोटकानां ज्वरवमनशिरः पीडने नाशकस्त्वम्